ओखरया पश्यन्तां योगक्षेमो नः कल्पतां। ॐ ब्राह्मणस्य मुखमासेद्बाहो राजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्म्यागोशूद्रो अजायत। ॐ भोसुराय नमः, महीदेवाय नमः। सर्वोच्चारार्थिगन्धाक्षतपुष्पाणि समर्पयामि। ततः परं आराधिक्यं प्रज्वालय शम्भुजया। ॐ जले ज्वाला स्थले ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्य व्यापनी ज्वाला ज्वाला देवी नमोस्तुते। ज्वालामालिन्यै नमः, ह्रीं रत्नेश्वर्यै नमः। ॐ इदगं हविः प्रजननं मे अस्तु दशवीरग्वं सर्वगणग्वं स्वस्ताये आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतो अस्मात् शुद्धत आरार्तिर्पार्थिवगवं रजः पितुरपरायोधामभिः दिवः सदा गोसबृहति वितिष्ठस आत्वेकं वर्तते तमः चन्द्रमा मनसो जास्तस्य सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। आरती के लिए सभी भोजन अपने स्थान पर खड़े हो जाओ।